ॐ श्री गणेशाय नमः। श्री महालक्ष्म्यै नमः। श्री महालक्ष्मी स्तोत्रम्। ॐ नमः कल्याणदे देवी, नमस्ते हरिवल्लभे, नमो भक्तप्रिये देवी, लक्ष्मी देवी नमोऽस्तु ते। नमो मायागृहीताङ्गी, नमोऽस्तु हरिवल्लभे, सर्वेश्वरि नमस्तुभ्यं, लक्ष्मी देवी नमोऽस्तु ते। महामाया विष्णुधर्म पत्नीरूपे हरिप्रिये, वाञ्छादात्री सुरेशानि, लक्ष्मी देवी नमोऽस्तु ते। उद्यद्भानुसहस्राभे नयनत्रयभूषिते, रत्नाधारे सुरेशानि, लक्ष्मी देवी नमोऽस्तु ते। विचित्रवसने देवी भवद्दुःखविनाशिनी, कुचभारनते देवी, लक्ष्मी देवी नमोऽस्तु ते। साधकाभीष्टदे देवी अन्नदानरते नघे, विष्णुवानन्दप्रदे मातर्लक्ष्मी देवी नमोऽस्तु ते। षट्कोणपद्ममध्यस्थे षडङ्गयुवतीमये, ब्रह्माण्यादिस्वरूपे च लक्ष्मी देवी नमोऽस्तु ते। देवी त्वं चन्द्रवदने सर्वसाम्राज्यदायिनी, सर्वानन्दकरे देवी, लक्ष्मी देवी नमोऽस्तु ते। पूजाकाले पठेद्यस्तु स्तोत्रमेतत् समाहितः, तस्य गेहे स्थिरा लक्ष्मीर्जायते नात्र संशयः। प्रातः काले पठेद्यस्तु मन्त्रपूजा पुरःसरम्, तस्य चान्न समृद्धि स्याद् वर्धमानो दिने दिने। ॐ नमः कल्याणदे देवी, नमस्ते हरिवल्लभे, नमो भक्तप्रिये देवी, लक्ष्मी देवी नमोऽस्तु ते। नमो मायागृहीताङ्गी, नमोऽस्तु हरिवल्लभे, सर्वेश्वरि नमस्तुभ्यं, लक्ष्मी देवी नमोऽस्तु ते। महामाया विष्णुधर्म पत्नीरूपे हरिप्रिये, वाञ्छादात्री सुरेशानि, लक्ष्मी देवी नमोऽस्तु ते। उद्यद्भानुसहस्राभे नयनत्रयभूषिते, रत्नाधारे सुरेशानि, लक्ष्मी देवी नमोऽस्तु ते। विचित्रवसने देवी भवद्दुःखविनाशिनी, कुचभारनते देवी, लक्ष्मी देवी नमोऽस्तु ते। साधकाभीष्टदे देवी अन्नदानरते नघे, विष्णुवानन्दप्रदे मातर्लक्ष्मी देवी नमोऽस्तु ते। षट्कोणपद्ममध्यस्थे षडङ्गयुवतीमये, ब्रह्माण्यादिस्वरूपे च लक्ष्मी देवी नमोऽस्तु ते। देवी त्वं चन्द्रवदने सर्वसाम्राज्यदायिनी, सर्वानन्दकरे देवी, लक्ष्मी देवी नमोऽस्तु ते। पूजाकाले पठेद्यस्तु स्तोत्रमेतत् समाहितः, तस्य गेहे स्थिरा लक्ष्मीर्जायते नात्र संशयः। प्रातः काले पठेद्यस्तु मन्त्रपूजा पुरःसरम्, तस्य चान्न समृद्धि स्याद् वर्धमानो दिने दिने। ॐ नमः कल्याणदे देवी, नमस्ते हरिवल्लभे, नमो भक्तप्रिये देवी, लक्ष्मी देवी नमोऽस्तु ते। नमो मायागृहीताङ्गी, नमोऽस्तु हरिवल्लभे, सर्वेश्वरि नमस्तुभ्यं, लक्ष्मी देवी नमोऽस्तु ते। महामाया विष्णुधर्म पत्नीरूपे हरिप्रिये, वाञ्छादात्री सुरेशानि, लक्ष्मी देवी नमोऽस्तु ते। उद्यद्भानुसहस्राभे। नयनत्रयभूषिते। रत्नाधारे सुरेशानि लक्ष्मीदेवि नमोऽस्तु ते। विचित्रवसने देवी भवद्दुःखविनाशिनी कुचभारनते देवी लक्ष्मीदेवि नमोऽस्तु ते। साधकाभीष्टदे देवी अन्नदानरते नघे विष्णुवानन्दप्रदे मातर्लक्ष्मीदेवि नमोऽस्तु ते। षट्कोणपद्ममध्यस्थे षडङ्गयुवतीमये ब्रह्माण्यादिस्वरूपे च लक्ष्मीदेवि नमोऽस्तु ते। देवि त्वं चन्द्रवदने सर्वसाम्राज्यदायिनी सर्वानन्दकरे देवी लक्ष्मीदेवि नमोऽस्तु ते। पूजाकाले पठेद्यस्तु स्तोत्रमेतत् समाहितः तस्य गेहे स्थिरा लक्ष्मीर्जायते नात्र संशयः। प्रातः काले पठेद्यस्तु मन्त्रपूजा पुरःसरम् तस्य चान्न समृद्धि स्याद् वर्धमानो दिने दिने। ॐ नमः कल्याणदे देवी नमस्ते हरिवल्लभे नमो भक्तप्रिये देवी लक्ष्मीदेवी नमोऽस्तु ते। नमो मायागृहीताङ्गी नमोऽस्तु हरिवल्लभे सर्वेश्वरि नमस्तुभ्यं लक्ष्मीदेवी नमोऽस्तु ते। महामाया विष्णुधर्म पत्नीरूपे हरिप्रिये वाञ्छादात्री सुरेशानि लक्ष्मीदेवी नमोऽस्तु ते। उद्यद्भानुसहस्राभे नयनत्रयभूषिते रत्नाधारे सुरेशानि लक्ष्मीदेवी नमोऽस्तु ते। विचित्रवसने देवी भवद्दुःखविनाशिनी कुचभारनते देवी लक्ष्मीदेवी नमोऽस्तु ते। साधकाभीष्टदे देवी अन्नदानरते नघे विष्णुवानन्दप्रदे मातर्लक्ष्मीदेवी नमोऽस्तु ते। षट्कोणपद्ममध्यस्थे षडङ्गयुवतीमये ब्रह्माण्यादिस्वरूपे च लक्ष्मीदेवी नमोऽस्तु ते। देवि त्वं चन्द्रवदने सर्वसाम्राज्यदायिनी सर्वानन्दकरे देवी लक्ष्मीदेवी नमोऽस्तु ते। पूजाकाले पठेद्यस्तु स्तोत्रमेतत् समाहितः तस्य गेहे स्थिरा लक्ष्मीर्जायते नात्र संशयः। प्रातः काले पठेद्यस्तु मन्त्रपूजा पुरःसरम् तस्य चान्न समृद्धि स्याद् वर्धमानो दिने दिने। ॐ नमः कल्याणदे देवी नमस्ते हरिवल्लभे नमो भक्तप्रिये देवी लक्ष्मीदेवी नमोऽस्तु ते। नमो मायागृहीताङ्गी नमोऽस्तु हरिवल्लभे सर्वेश्वरि नमस्तुभ्यं लक्ष्मीदेवी नमोऽस्तु ते। महामाया विष्णुधर्म पत्नीरूपे हरिप्रिये वाञ्छादात्री सुरेशानि लक्ष्मीदेवी नमोऽस्तु ते। उद्यद्भानुसहस्राभे नयनत्रयभूषिते रत्नाधारे सुरेशानि लक्ष्मीदेवी नमोऽस्तु ते। विचित्रवसने देवी भवद्दुःखविनाशिनी कुचभारनते देवी लक्ष्मीदेवी नमोऽस्तु ते। साधकाभीष्टदे देवी अन्नदानरते नघे विष्णुवानन्दप्रदे मातर्लक्ष्मीदेवी नमोऽस्तु ते। षट्कोणपद्ममध्यस्थे षडङ्गयुवतीमये ब्रह्माण्यादिस्वरूपे च लक्ष्मीदेवी नमोऽस्तु ते। देवि त्वं चन्द्रवदने सर्वसाम्राज्यदायिनी सर्वानन्दकरे देवी लक्ष्मीदेवि नमोऽस्तु ते। पूजाकाले पठेद्यस्तु स्तोत्रमेतत् समाहितः। तस्य गेहे स्थिरा लक्ष्मीर्जायते नात्र संशयः। प्रातः काले पठेद्यस्तु मन्त्रपूजा पुरःसरम्। तस्य चान्न समृद्धि स्याद् वर्धमानो दिने दिने। ॐ नमः कल्याणदे देवी नमस्ते हरिवल्लभे। नमो भक्तप्रिये देवी लक्ष्मीदेवी नमोऽस्तु ते। नमो मायागृहीताङ्गी नमोऽस्तु हरिवल्लभे। सर्वेश्वरि नमस्तुभ्यं लक्ष्मीदेवी नमोऽस्तु ते। महामाया विष्णुधर्म पत्नीरूपे हरिप्रिये। वाञ्छादात्री सुरेशानि लक्ष्मीदेवी नमोऽस्तु ते। उद्यद्भानुसहस्राभे नयनत्रयभूषिते। रत्नाधारे सुरेशानि लक्ष्मीदेवी नमोऽस्तु ते। विचित्रवसने देवी भवद्दुःखविनाशिनी। कुचभारनते देवी लक्ष्मीदेवी नमोऽस्तु ते। साधकाभीष्टदे देवी अन्नदानरते नघे। विष्णुवानन्दप्रदे मातर्लक्ष्मीदेवी नमोऽस्तु ते। षट्कोणपद्ममध्यस्थे षडङ्गयुवतीमये। ब्रह्माण्यादिस्वरूपे च लक्ष्मीदेवी नमोऽस्तु ते। देवी त्वं चन्द्रवदने सर्वसाम्राज्यदायिनी। सर्वानन्दकरे देवी लक्ष्मीदेवी नमोऽस्तु ते। पूजाकाले पठेद्यस्तु स्तोत्रमेतत् समाहितः। तस्य गेहे स्थिरा लक्ष्मीर्जायते नात्र संशयः। प्रातः काले पठेद्यस्तु मन्त्रपूजा पुरःसरम्। तस्य चान्न समृद्धि स्याद् वर्धमानो दिने दिने। ॐ नमः कल्याणदे देवी नमस्ते हरिवल्लभे। नमो भक्तप्रिये देवी लक्ष्मीदेवी नमोऽस्तु ते। नमो मायागृहीताङ्गी नमोऽस्तु हरिवल्लभे। सर्वेश्वरि नमस्तुभ्यं लक्ष्मीदेवी नमोऽस्तु ते। महामाया विष्णुधर्म पत्नीरूपे हरिप्रिये। वाञ्छादात्री सुरेशानि लक्ष्मीदेवी नमोऽस्तु ते। उद्यद्भानुसहस्राभे नयनत्रयभूषिते। रत्नाधारे सुरेशानि लक्ष्मीदेवी नमोऽस्तु ते। विचित्रवसने देवी भवद्दुःखविनाशिनी। कुचभारनते देवी लक्ष्मीदेवी नमोऽस्तु ते। साधकाभीष्टदे देवी अन्नदानरते नघे। विष्णुवानन्दप्रदे मातर्लक्ष्मीदेवी नमोऽस्तु ते। षट्कोणपद्ममध्यस्थे षडङ्गयुवतीमये। ब्रह्माण्यादिस्वरूपे च लक्ष्मीदेवी नमोऽस्तु ते। देवी त्वं चन्द्रवदने सर्वसाम्राज्यदायिनी। सर्वानन्दकरे देवी लक्ष्मीदेवी नमोऽस्तु ते। पूजाकाले पठेद्यस्तु स्तोत्रमेतत् समाहितः। तस्य गेहे स्थिरा लक्ष्मीर्जायते नात्र संशयः। प्रातः काले पठेद्यस्तु मन्त्रपूजा पुरःसरम्। तस्य चान्न समृद्धि स्याद् वर्धमानो दिने दिने। ॐ नमः कल्याणदे देवी नमस्ते हरिवल्लभे। नमो भक्तप्रिये देवी लक्ष्मीदेवी नमोऽस्तु ते। नमो मायागृहीताङ्गी नमोऽस्तु हरिवल्लभे। सर्वेश्वरि नमस्तुभ्यं लक्ष्मीदेवी नमोऽस्तु ते। महामाया विष्णुधर्म। पत्नीरूपे हरिप्रिये। वाञ्छादात्री सुरेशानि लक्ष्मीदेवि नमोऽस्तु ते। उद्यद्भानुसहस्राभे नयनत्रयभूषिते रत्नाधारे सुरेशानि लक्ष्मीदेवि नमोऽस्तु ते। विचित्रवसने देवी भवद्दुःखविनाशिनी कुचभारनते देवी लक्ष्मीदेवि नमोऽस्तु ते। साधकाभीष्टदे देवी अन्नदानरते नघे विष्णुवानन्दप्रदे मातर्लक्ष्मीदेवि नमोऽस्तु ते। षट्कोणपद्ममध्यस्थे षडङ्गयुवतीमये ब्रह्माण्यादिस्वरूपे च लक्ष्मीदेवि नमोऽस्तु ते। देवि त्वं चन्द्रवदने सर्वसाम्राज्यदायिनी सर्वानन्दकरे देवी लक्ष्मीदेवि नमोऽस्तु ते। पूजाकाले पठेद्यस्तु स्तोत्रमेतत् समाहितः तस्य गेहे स्थिरा लक्ष्मीर्जायते नात्र संशयः। प्रातः काले पठेद्यस्तु मन्त्रपूजा पुरःसरम् तस्य चान्न समृद्धिः स्याद् वर्धमानो दिने दिने। ॐ नमः कल्याणदे देवी नमस्ते हरिवल्लभे नमो भक्तप्रिये देवी लक्ष्मीदेवि नमोऽस्तु ते। नमो मायागृहीताङ्गी नमोऽस्तु हरिवल्लभे सर्वेश्वरि नमस्तुभ्यं लक्ष्मीदेवि नमोऽस्तु ते। महामाया विष्णुधर्म पत्नीरूपे हरिप्रिये वाञ्छादात्री सुरेशानि लक्ष्मीदेवि नमोऽस्तु ते। उद्यद्भानुसहस्राभे नयनत्रयभूषिते रत्नाधारे सुरेशानि लक्ष्मीदेवि नमोऽस्तु ते। विचित्रवसने देवी भवद्दुःखविनाशिनी कुचभारनते देवी लक्ष्मीदेवि नमोऽस्तु ते। साधकाभीष्टदे देवी अन्नदानरते नघे विष्णुवानन्दप्रदे मातर्लक्ष्मीदेवि नमोऽस्तु ते। षट्कोणपद्ममध्यस्थे षडङ्गयुवतीमये ब्रह्माण्यादिस्वरूपे च लक्ष्मीदेवि नमोऽस्तु ते। देवि त्वं चन्द्रवदने सर्वसाम्राज्यदायिनी सर्वानन्दकरे देवी लक्ष्मीदेवि नमोऽस्तु ते। पूजाकाले पठेद्यस्तु स्तोत्रमेतत् समाहितः तस्य गेहे स्थिरा लक्ष्मीर्जायते नात्र संशयः। प्रातः काले पठेद्यस्तु मन्त्रपूजा पुरःसरम् तस्य चान्न समृद्धिः स्याद् वर्धमानो दिने दिने।